नमः शंभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च मृत्युंजय महारुद्र महाकालेश्वराय नमो नमः सांब सदा शिवाय नमो नमः पयः पृथिव्यां पय ओखदे कुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मतं कामधेनुसमुत्पन्नं सर्वेषां जीवनं परं पावनं विघ्नेतुश्च महारुद्राय नमो नमः मृत्युंजयाय रुद्राय नीलकंठाय शंभवे अमृतेशाय सर्वाय महादेवाय ते नमः मृत्युंजय महाकाल त्राहिमां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बंधने पय स्नानं समर्पयामि पय स्नानान्तरेण शुद्धोदक जल स्नानम् ओं नमः शंभवाय च वयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च महारुद्राय महाकालेश्वराय नमः।